अथ श्री सूर्य स्तवराज स्तोत्रम्। ॐ अस्य श्री सूर्य स्तवराज स्तोत्रस्य श्री वसिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपाप क्षय पूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो वृद्धश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। ॐ
रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद्विमुक्तवान्। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद्विमुक्तवान्। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिः अलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः
तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद्विमुक्तवान् ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्कासं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद्विमुक्तवान् ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्कासं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः
यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान् ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपातिप्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान् ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिः अलङ्कृतम् ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च
बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिरलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत। शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद्रोगाद्विमुक्तवान्। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमीपुष्पशङ्कासं पद्मादिभिरलङ्कृतम्। ॐ विकर्तनो विवश्वाश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। एकविंशतित्येष स्तव इष्ट सदा मम श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबाहो द्वे सन्ध्ये स्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्व प्रणश्यति ममाग्रतः। एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत।
शाम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद्विमुक्तवान्।